हरिः ॐ। ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतो त इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तन्वाशन्तमया गिरिशन्ता विचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरिरतां कुरु माहिगोषेः। पुरुखं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मग् सुमना असद। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखग। आहिंश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव। असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। जे चैनग्मुरुद्रा अभितो दिक्षुश्रिताः। सहस्रशो वैखाग्मुहेडईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृश्रन्नुदहार्जः। सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके। अधो ये अस्य सतवानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्जाम। जाश्च ते हस्त एकवाः पराता भगवो गप। दिव्यन्धनुः कपर्दिनो विशल्यो बाणवांउत। अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमायक्ष्मया परिभुज। परिते धन्वनो हेतिरसमान् वृणक्तु विश्वतः। अथो ज इखुरिस्तवारे असमन्निधेहितम्। भवतत्यधनुष्ट्वग् सहस्राक्षशते खुदे। निशीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधायानातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं। मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोकेतनये मान आयुखे मानो गोकुमानो अश्वे खुरीरिखः। मानो वीरान् रुद्रभामिनो बधीरिह विकमन्तः। सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्पिञ्जराय द्विखीमदे पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनेनानां पतये नमो नमो भवस्य हेत्यै जगदां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौखदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय दया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिने ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिगाग्मुसद्भ्यो मुष्णदां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विश्रेजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो स्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तिभ्यश्च वो नमो नम उगणाभ्यस्त्रगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातापतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीत्रेभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निकादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः श्वनिभ्यो मृगयुभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः। शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च पित्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मे दुष्टमाय चेकुमते च नमो रसवाय च वामनाय च नमो बृहते च बर्हीयसे च नमो वृद्धाय च समृद्धे च नमोऽग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय च पसवन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्हाय च नमो जघन्याय च भुज्ञाय च नमः सोऽभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः उर्वर्जाय च खल्याय च वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुखेणाय च शूरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमृशाय च नमो निखङ्गिणे चेकुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कुप्याय च वट्याय च नमो वीर्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो बर्ख्याय च नमो वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च पार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शक्र्याय च फेन्याय च नमः सिकत्याय च प्रभाष्याय च नमः त्रिगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः इरिण्याय च प्रपथ्याय च नमो व्रजाय च गोष्ठ्याय च नमस्तल्याय च गेशाय च नमो हृदयाय च निवेक्याय च नमः काट्याय च गभ्व।